नमो नमः। हिमसंस्कृतवार्तायां भवतां सर्वेषां स्वागतम्। अहमस्मि कमलशर्मा। सम्प्रति मुख्यवार्ताः श्रूयन्ताम्। लोकसभानिर्वाचनस्य कृते भाजपादलेन मोदी की गारण्टी इति नाम्ना घोषणापत्रं प्रकाशितम्। 47-उत्तर-2000 भारतं विकसितराष्ट्रं कर्तुं लक्ष्यं निर्धारितम्। पृथिवीविज्ञानमन्त्रालयेन अस्मिन् वर्षे देशे मानसूनवृष्टेः सामान्यतः उपरि भवितुं सम्भावना प्रकटिता। लोकसभानिर्वाचनस्य प्रथमचरणात् पूर्वं प्रवर्तनसंस्थाभिः 50,000-140 कोटिरूप्यकाणाम् अभिलेखराशिः वशीकृता। गृहमन्त्रालयः सामाजिकमाध्यमेषु चीनस्य LAC नगरस्य अतिक्रमणस्य समाचारान् दुर्भावनापूर्णान् इति कथयति। भारतस्य उज्बेकिस्तानस्य च मध्ये भवितुं शक्नोति संयुक्तसैन्यं। भारतीयसैनिकानाम् एकं दलम् उज्बेकिस्तानदेशं प्रति प्रस्थितवान्। मंडी संसदीय निर्वाचन क्षेत्रस्य भाजपा प्रत्याशी कंगना रनौतः तिब्बती धार्मिकनेता दलाई लामा इत्यनेन सह मिलितवती। समागमानन्तरं कंगना अवदत् यत् एषः अनुभवः अतुलनीयः वर्तते इति वार्ताः। अधिकविस्ताराय अस्माकम् अन्तर्जालपुटं himsanskrit.com इति पश्यन्तु। धन्यवादः। जयतु संस्कृतं, जयतु भारतम्।